Chapter 14, Sloka 25. मानापमानयोस्तुल्यः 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 तुल्यो मित्रारिपक्षयोः तुल्यो मित्रारिपक्षयोः तुल्यो मित्रारिपक्षयोः मानापमानयोस्तुल्यः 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 तुल्यो मित्रारिपक्षयोः सर्वारंभ परित्यागी सर्वारंभ परित्यागी गुणातीत स उच्यते गुणातीत स उच्यते गुणातीत स उच्यते सर्वारंभ परित्यागी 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 गुणातीत स उच्यते मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारंभ परित्यागी गुणातीत स उच्यते. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.